दशमस्कन्धः अथाष्टाशीतितमोऽध्यायः 88th chapter from श्लोका 1. राजोवाच देवासुरमनुष्येषु ये भजन्ति अशिवं शिवम् प्रायस्ते धनिनो भोजा न तु लक्ष्म्याः पतिं हरिम् राजोवाच देवासुरमनुष्येषु ये भजन्त्यशिवं शिवम् प्रायस्ते धनिनो भोजा न तु लक्ष्म्याः पतिं हरिम् एतद्वेदुतुमिच्छामः सन्देहोऽत्र महान् हिनः विरुद्धशीलयो बभ्रोः विरुद्धा भजतां गतिः श्रीशुक उवाच शिवः शक्तियुतः शश्वते त्रिलिङ्गो गुणसंवृतः ऐकारिकस्तैजसश्च तामसश्चेत्यहं त्रिधा ततो विकारा अभवन् षोडशामीषु कञ्चन उपधावन् विभूतीनां सर्वसाम् अश्नुते गतिम् हरिर्हि निर्गुणः साक्षात् पुरुषः प्रकृतेः परः स सर्वदृक् उपद्रष्टा तं भजन् निर्गुणो भवेत् निवृत्तेषु अश्वमेधेषु राजा युष्मत्पितामहः शृण्वन् भगवतो धर्मान् अपृच्छत् इदमच्युतम्
कामः शृण्वन् भगवतो धर्मं रक्षसमिदमच्युतम् स आह भगवान् तस्मै प्रीतः शुश्रूषवे प्रभुः भगवान् तस्मै प्रीतः शुश्रूषवे प्रभुः सः भगवान् तस्मै प्रीतः शुश्रूषवे प्रभुः नृणामि श्रेयसार्थाय योऽवतीर्णो यदोकुले श्रीभगवानुवाच यस्याहम् अनुगृह्णामि हरिष्ये तद्धनं शनैः ततो धनं त्यजन्त्यस्य स्वजना दुःखदुःखितम् श्रीभगवानुवाच यस्यामनुगृह्णामि हरिष्ये तद्धनं शनैः ततो धनं त्यजन्त्यस्य स्वजना दुःखदुःखितम् स यदा विदथोद्योगो निर्विण्णः स्याद्धने हया मत्परे कृतमैत्रस्य करिष्ये मदनुग्रहम् तद्ब्रह्म परमं सूक्ष्मं चिन्मात्रं सदनन्तकम् अतो मां सुदुराराध्यं हित्वान्यान् भजते जनः तद्ब्रह्म परमं सूक्ष्मं चिन्मात्रं सदनन्तकम् अतो मां सुदुराराध्यं हित्वान्यान् भजते जनः ततस्त आशुतोषेभ्यो लब्धराज्यश्रियो धताः मत्ताः प्रमत्ता वरदान् विस्मरन्ति अवजानते आशुतोषेभ्यो लब्धराज्यश्रियो धताः मत्ता प्रमत्ता वरदान् विस्मरन्ति अवजानते श्रीशुक उवाच शापप्रसादयोरीशा ब्रह्म विष्णुशिवादयः सद्यः शापप्रसादोऽङ्ग शिवो ब्रह्मा न च अच्युतः श्रीशुक उवाच शापप्रसादयोगीशाब्रह्मविष्णुशिवादयः अत्र
च उदाहरन्तीमम् इतिहासं पुरातनम् नृकासुराय गिरिशो वरं दत्त्वापसङ्कटम् ऋको नामासुरः पुत्रः शकुनेः पतिनारदम् दृष्ट्वा आशुतोषं पप्रच्छ देवेषु त्रिषु दुर्मतिः आह देवं गिरिशम् उपाधावाशु सिद्ध्यति योल्पाभ्यां गुणदोषाभ्यामाशु तुष्यति कुप्यति दशास्य बाणयोस्तुष्टः स्तुवतोर्वन्दिनोरिव ऐश्वर्यमतुलं दत्त्वा तत आपसु सङ्कटम् इत्यादिष्टस्तमसुर उपाधावत् स्वगात्रतः तेदार आत्मक्रव्येन जिह्वानो अग्निमुखं हरम् देवोपलब्धिमप्राप्य निर्वेदात् सप्तमेहनी शिरोवृश्चत् स्वधितिना तत्तीर्थक्लिन्नमूर्धजम् तदा महाकारुणिकः स दुर्जटिः यथा वयं चाग्निरिवोथितो नलात् विकृत्य भुजयो न्यवारयत्
तत्स्पर्शनाद् भूय उपस्कृता कृतिः तमाह चाङ्गालमलं वृणीष्व मे यथाभिकामं वितरामि ते वरम् ईगेयतो येन नृणां प्रपद्यताम् अहो त्वयात्मा वृषमर्ध्यते वृथा एवं सर्वे पापीयान् वरं भूतभयावहम् यस्य यस्य करं शीर्ष्णि दास्ये स म्रियतामिति श्रुत्वा भगवान् रुद्रः दुर्मना इव भारत ओमिति प्रहसन्तस्मै ददेहेरमृतं यथा इत्युक्तः सोऽसुरो नूनं गौरीहरणलालसः ततद्वरपरीक्षार्थं शम्भोर्मूर्ध्नि किलासुरः स्वहस्तं दातुमारेभे सोऽबिभ्यत् स्वकृतान् शिवः तेनोपसृष्टः सन्तस्तः पराधावान् स वेपतुः यावदन्तं दिवो भूमेः काष्ठानाम् उदगादुदक्
अजानन्तः प्रतिविधिं तूष्णीमासन् सुरेश्वराः ततो वैकुण्ठमगमत् भास्वरं तमसः परम् यत्र नारायणः साक्षात् न्यासिनां परमागतिः तान्तानां न्यस्तदण्डानां यतो नावर्तते गतः तथा व्यसनं दृष्ट्वा भगवान् वृजिनार्दनः दूरात् प्रत्युदीयात् भूत्वा वटुको योगमायया तं तथा व्यसनं दृष्ट्वा भगवान् वृजिनार्दनः दूरात् प्रत्युदीयात् भूत्वा वटुको योगमायया मेखलाजिनदण्डाक्षैः तेजसाग्निरिवज्ज्वलन् अभिवादयामास च तं कुशपानिर्विनीतवत् श्रीभगवानुवाच शाकुनेय भवान् व्यक्तं श्रान्तः किं दूरमागतः तनं विश्रम्यता पुंस आत्मायं सर्वकामधुक् यदि न श्रवणायालं युष्मद्यवसितं विभो अन्यथा प्रायशः पुंभिः धृतैः स्वार्थान् समीहते श्रीहरये नमः।